अथ एकोनसप्ततितमः सर्गः। दशरथजनकसमागमः। ततो रात्र्यां व्यतीतायां सोपाध्यायः स बान्धवः। राजा दशरथो हृष्टः सुमन्त्रमिदमब्रवीत्। अद्य सर्वे धनाध्यक्षा धनमादाय पुष्कलं व्रजन्त्वग्रे सुविहिता नानारत्नसमन्विताः। चतुरङ्गबलं सर्वं शीघ्रं निर्यातु सर्वशः। ममाज्ञासमकालं च यानयुग्यमनुत्तमं वसिष्ठो वामदेवश्च जाबालीरथकाश्यपः मार्कण्डेयः सुदीर्घाय ऋषिः कात्यायनस्तथा। एते द्विजाः प्रयान्त्वग्रे स्यनन्दं योजयस्व मे यथा कालत्ययो न स्याद्दूता हि त्वरयन्ति मां वचनात्तो नरेन्द्रस्य सा सेना चतुरङ्गिनी। राजान ऋषिभिः सार्धं व्रजन्तं पृष्ठतोऽन्वगात् गत्वा चतुरहं मार्गं विदेहानभ्युपेयिवान्। राजा तो जनकः श्रीमान् श्रुत्वा पूजामकल्पयत्। ततो राजानमासाद्य वृद्धं दशरथं नृपं जनको मुदितो राजा हर्षं च परमं ययौ। उवाचा च नरश्रेष्ठो नरश्रेष्ठं मुदान्वितः स्वागतं ते महाराजा द्विष्ट्या प्राप्तोऽसि राघव पुत्रयोरुभयस्प्रीतिं लप्स्यसे वीर्यनिर्जितां। दिष्ट्या प्राप्तो महातेजा वसिष्ठो भगवान् ऋषिः सह सर्वै द्विजश्रेष्ठैः देवैरिव शतक्रतुः। दिष्ट्या मे निर्जिता विघ्ना दिष्ट्या मे पूजितं कुलं राघवैः सह संवादाद्वीर्यते वीर्यश्रेष्ठैर्महात्मभिः। श्वः प्रभाते नरेन्द्र त्वं निर्वर्तयितुमर्हसि यज्ञस्यान्ते नरश्रेष्ठा विवाहं ऋषिसम्मतं। तस्य तद्वचनं श्रुत्वा ऋषिमध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाचा महीपतिं प्रतिग्रहो दातृवशः श्रुतो मे तन्मया पुरा यथा वक्षसि धर्मज्ञा तत्करिष्यामहे वयं धर्मिष्ठं च यशस्यं च वचनं सत्यवादिनः। श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः। ततः सर्वे मुनिगणाः परस्परसमागमे हर्षेण महता युक्तास्तां निशामवसन् सुखम्। अथ रामो महातेजा लक्ष्मणेन स्वयं ययौ विश्वामित्रं पुरस्कृत्य पितुः पादावुपस्पृशन्। राजा च राघवौ पुत्रौ निशाम्याः परिहर्षितः उवासा परमप्रीतो जनकेनाभिपूजितः। जनको,पि महातेजाः क्रियां धर्मेण तत्त्ववित् यज्ञस्य च सुताभ्यां च कृत्वा रात्रिमुवासः। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे दशरथजनकसमागमो नाम एकोनसप्ततितमः सर्गः। अथ सप्ततितमः सर्गः कन्यावरणम्। ततः प्रभाते जनकः कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं भ्राता मम महातेजा यवीयानतिधार्मिकः कुशध्वज इति ख्यातः पुरीमध्यवसच्छुभां वार्याफलकपर्यन्तां पिबन्निक्षुमतीं नदीं साङ्काश्यां पुण्यसङ्काशां विमानमिव पुष्पकं तमहं द्रष्टुमिच्छामि यज्ञगोप्ता समे मतः। प्रीतिं सोऽपि महातेजा इमां भोक्ता मया सह। एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगताः केचिदव्यग्रा जनकस्तान् समादिशत्। शासनात्तो नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुमिन्द्राज्ञया यथा साङ्काश्यां ते समागम्या ददृशुश्च
कुशध्वजं न्यवेदयन् यथा वृत्तं जनकस्य च चिन्तितं तद्वृत्तं नृपतिः श्रुत्वा दूरश्रेष्ठैर्महाजवैः आज्ञयाथा नरेन्द्रस्य आजगामाकुशध्वजः सददर्श महात्मानं जनकं धर्मवत्सलं सोऽभिवाद्याशतानन्दं जनकं चापि धार्मिकः राजार्हं परमं दिव्यम् आसनं सोऽध्यरोहत उपविष्टावुभौ तौ तु भ्रातरामिव तौजसौ प्रेषयामास तुर्वीरौ मन्त्रिश्रेष्ठं सुदामनं गच्छात् मन्त्रीपते शीघ्रं मैक्ष्वाकमितमप्रभम् आत्मजैः सह धुर्धर्षं मानयस्वासमन्त्रिणम् औपकार्यं स गत्वा तु रघूणां कुलवर्धनं ददर्श शिरसा चैनम् अभिवाद्येदमब्रवीत् अयोध्याधिपते वीराद्वैदेहो मिथिलाधिपः सत्वां द्रष्टुं व्यवसितः सोपाध्याय पुरोहितं मन्त्रिश्रेष्ठावचः श्रुत्वा राजा सर्षिगणस्तदा सबन्धुरगमत्तत्र जनको यत्र वर्तते स राजा मन्त्रिसहितः सोपाध्यायः स बान्धवः वाक्यं वाक्यविदां श्रेष्ठो वैदेहमिदमब्रवीत् विदितं ते महाराजा इक्ष्वाकुकुलदैवतं वक्ता सर्वेषु कृत्येषु वसिष्ठो भगवान् ऋषिः विश्वामित्राभ्यनुज्ञातः सह सर्वैर्महर्षिभिः एष वक्ष्यति धर्मात्मा वसिष्ठो मे यथाक्रमम् एवमुक्ता नरश्रेष्ठे विदाग्नां मध्ये महात्मनां तूष्णीं भूते दशरथे वसिष्ठो भगवान् ऋषिः उवाच वाक्यं वाक्यज्ञो वैदेहं सुपरोधसम् अव्यक्तप्रभवो ब्रह्मा शाश्वतो नित्य अव्ययः तस्मान्मरीचिः सञ्जज्ञे मरीचिः कश्यपः सुतः विवस्वान् कश्यपाज्जज्ञे मनुर्वैवस्वतः स्मृतः मनुः प्रजापतिः पूर्वम् इक्ष्वाकस्तु मनोः सुतः तमीक्ष्वाकमयोध्यायां राजानं विधिपूर्वकम् इक्ष्वाकोऽस्तु सुतः श्रीमान् कुक्षिरित्येव विश्रुतः कुक्षेरथात्मजः श्रीमान् विकुक्षीरतपद्यतः विकुक्षेस्तु महातेजा बाणः पुत्रप्रतापवान् बाणस्य तु महातेजा अनरण्यः प्रतापवान् अनरण्यात् पृथग्जज्ञे त्रिशङ्कस्तु पृथो सुतः त्रिशङ्कोरभवत्पुत्रो दुन्धुमारो महायशाः दुन्धुमारान् महातेजाय युवनाश्वोऽव्यजायत युवनाश्वसुतस्त्वासीन् मान्धाता पृथिवीपतिः मान्धातुस्तु सुतः श्रीमान् सुसन्धिरुदपद्यत सुसन्धेरेऽपि पुत्रौ द्वौ ध्रुवसन्धि प्रसेनजित् यशस्वी ध्रुवसन्धेस्तु भरतो नाम नामतः भरतात्तु महातेजा असितो नाम जातवान् यस्यैते प्रतिराजाना उदपद्यन्तशत्रवः हैहायासालजङ्घाश्चाशूराश्चाशशिबिन्दवः तांस्तु सा प्रतियुध्वन् वैयुद्धे राज्यात् प्रवासितः हिमवन्तमुपागम्य भृगु प्रस्रवणे वसत् असितोल्बबलो राजा कालधर्ममुपेयिवान् द्वे चास्या भार्ये गर्भिण्यो बभूवतुरिति श्रुतम् एका गर्भाविनाशाया सपत्नी सगरं ददौ ततः शैलवरे रम्ये बभूवाभीरतो मुनिः भार्गवश्च्यवनो नामा हिमवन्तमुपाश्रितः तत्रैका तु महाभागा भार्गवं देववर्चसं ववन्दे पद्मपत्राक्षी काङ्क्षन्ती सुतमात्मनः तं ऋषिं साभ्युपागम्य कालिन्दी चाभ्यवादयत् स ताभ्यामवदद्विप्रः पुत्रेप्सुं पुत्रजन्मनि तव कुक्षौ महाभागे सुपुत्रः सुमहाबलः महावीर्यो महातेजा अचिरात् सञ्जनिष्यति गरेणा सहितः श्रीमान् माशुचः
कमलेक्षणे एवमुक्त्वा महातेजा असिते स्वर्गते सति विधाया चेतो नृपतौ विद्युल्लेखेव सुप्रभा च्यवनं तु नमस्कृत्या राजपुत्री पतिव्रता पतिशोकातुरा तस्मात् पुत्रं देवी व्यजायत सपत्न्या तु गरस्तस्यै दत्तो गर्भजिघांसया सह तेनागरेणैवा जातः सा सगरोऽभवत् सगरस्यासमञ्जस्तु असमञ्जादथांशुमान् दिलीपोंशुमतः पुत्रो दिलीपस्य भगीरथः भगीरथात् ककुस्तोऽभूत् ककुस्तस्य रघुसुतः रघोस्तु पुत्रस्तस्त्वे तेजस्वी प्रवृद्धः पुरुषादकः कल्माषापादो ह्यभवत् तस्माज्जातश्च शङ्खणः सुदर्शनः शङ्खणस्य अग्निवर्णः सुदर्शनात् शीघ्रागस्त्वग्निवर्णस्य शीघ्रगस्य मरुःसुतः मरोः प्रशुश्रुकस्तासीत् अम्बरीषः प्रशुक्रात् अम्बरीषस्य पुत्रो भुन्नहुषः पृथिवीपतिः नहुषस्य ययातिश्च नाभागस्तु ययातिजः नाभागस्य बभूवाजः अजाद्दशरथोऽभवत् अस्माद्दशरथाज्जातो भ्रातरौ रामलक्ष्मणौ आदिवंशाविशुद्धानां राज्ञां परमधर्मिणां इक्ष्वाकुकुलजातानां वीराणां सत्यवादिनां रामलक्ष्मणयोरर्थे तत्सुते वरये नृपा सदृशाभ्यां नरश्रेष्ठा सदृशे दातुमर्हसि। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे कन्यावरणं नाम 70तमः सर्गः। अथ 1सप्ततितमः सर्गः। कन्यादानप्रतिश्रवः। एवं ब्रुवाणं जनकः प्रत्युवाच कृताञ्जलिः श्रोतुमर्हसि भद्रन्ते कुलं नः परिकीर्तितं प्रदाने हि मुनिश्रेष्ठा कुलं निरवशेषतः वक्तव्यं कुलजातेन तन्निबोध महामुने राजा भूत्रिषु लोकेषु विश्रुतस्वेन कर्मणा निमिः परमधर्मात्मा सर्वसत्त्ववताम्बरः तस्य पुत्रो मिथिर्नाम जनको मिथिपुत्रतः प्रथमो जनको राजा जनकादप्युदावसुः उदावासोस्तु धर्मात्मा जातो वै नन्दिवर्धनः नन्दिवर्धनपुत्रस्तु सुकेतुर्नाम नामतः सुकेतोरपि धर्मात्मा देवरातो महाबलः देवरातस्य राजर्षे बृहद्रथ इति श्रुतः बृहद्रथशूरोभ्योन्महावीरः प्रतापवान् महावीरस्य धृतिमान् सधृतिः सत्यविक्रमः सुधृतेरपि धर्मात्मा दृष्टकेतुः सुधार्मिकः दृष्टकेतोस्तु राजर्षे हर्षयश्व इति विश्रुतः हर्षयस्वस्य मरोः पुत्रः प्रतीन्दकः प्रतीन्धकस्य धर्मात्मा राजा कीर्तिरथः सुतः पुत्रकीर्तिरथस्यापि देवमीढ इति श्रुतः देवमीढस्य विबोधस्य महीधृकसुतो राजा कीर्तिरातो महाबलः कीर्तिरातस्य राजर्षे महारोमा व्यजायत महारोम्णस्तु धर्मात्मा स्वर्णरोमा व्यजायत स्वर्णरोम्णस्तु राजर्षे ह्रस्वरोमा व्यजायत तस्य पुत्रद्वयं जज्ञे धर्मज्ञस्य महात्मनः ज्येष्ठो हनुमजोद्भ्राता मम वीरः कुशध्वजः मां तो ज्येष्ठं पिता राज्ये सोऽभीषिच्य नराधिपः कुशध्वजं समावेश्य भारं मयि वनं गतः वृद्धे पितरि स्वर्याते धर्मेणाधुरमाह्वहन् भ्रातरं देवसङ्काशं स्नेहात् पश्यन् कुशध्वजं कस्यचित्वथ कालस्य साङ्काश्यादागतः पुरात् सुधन्वा वीर्यवान् राजा मिथिलामवरोधकः स च मे प्रेषयामासा शैवं धनरुनुत्तमं सीता कन्या च पद्माक्षी मह्यं वै दीयतामिति तस्या
तस्या प्रदान् ब्रह्मर्षे युद्धमासीन्महा मया सह साहतोऽभिमुखो राजा सुधन्वा तु मया रणे निहत्यं त्वं मुनिश्रेष्ठा सुधन्वानं नराधिपं साङ्काश्ये भ्रातरं वीरम् अभ्यषिञ्चं कुशध्वजं कनीयानेश मे भ्राता अहं ज्येष्ठो महामुने ददामि परमप्रीतो वद्धौ ते मुनिपुङ्गव सीतां रामाय भद्रन्ते ऊर्मिलां लक्ष्मणाय च वीर्यशुल्कां मम सुतां सीतां सुरसुतोपमां द्वितीयामूर्मिलां चैवात्रिर्ददामि न संशयः रामलक्ष्मणयो राजन् गोदानं कारयस्वः पितृकार्यं च भद्रन्ते ततो वैवाहिकं कुरु मघाव्यहदा ह्यद्य महाबाहो तृतीये दिवसे विभो फल्गुन्यामुत्तरे राजंस्तस्मिन् वैवाहिकं कुरु रामलक्ष्मणयोरर्धे नादानं कार्यं सुखोदयम्। ॐ तत्सत्। श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे कन्यादानप्रतिश्रवो नाम 1सप्ततितमः सर्गः।